वस्त्रयज्ञं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेन स्नानम् ओम आपोहिष्ठामयो भवस्तानभूत्ये दधादना महेरणाय चक्षुषे यो वस्यमतमोदशस्तस्य भाजयदेहः उषतीव महतरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः श्रीमते विश्वक्सेनाय नमः स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रम् ओम युवं वस्त्राणि पीवसावसाधे युवोरुच्छिद्रामन्तवोह सर्गाः अवातरतमनुतानि विश्वा अर्तेन मित्रावरुणा सचेथे विश्वक्सेनाय नमः वस्त्रयुग्मं समर्पयामि उत्तरीयं समर्पयामि ऊर्ध्वपुण्ड्रान् धारयामि विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। श्रीमते